शुक्र श्लोकम् श्लोकम् श्लोकं हे मकुन्दमणालावं दैत्यानां परमगुरु भार्गवं प्रणमाम्यहम् ॐ शुक्राय नमः ॐ शुचये नमः सुभगुणाय नमः ॐ सुबधाय नमः ॐ शुभलक्ष्मणाय नमः ॐ शोभनाक्षाय नमः ॐ शुभ्ररूपाय नमः ॐ शुद्धस्फटिकभास्वराय नमः ॐ धीरार्तिहराय नमः ॐ दयगुरवे नमः ॐ देवाभिनन्दिताय नमः ॐ काव्यासय नमः ॐ कामपालनाय नमः ॐ कवये नमः ॐ कल्याणदायकाय नमः ॐ भद्रमुमूर्तये नमः ॐ भद्रगुणाय नमः ॐ भार्गवाय नमः ॐ भक्तपालनाय नमः ॐ भोगदाय नमः ॐ भुवनाध्यक्षाय नमः ॐ भुक्तिमुक्ति नमः ॐ चारुशीलाय नमः ॐ चारुरूपाय नमः ॐ चारुचन्द्रनिभनाय नमः ॐ निधये नमः ॐ निखिलशास्त्रज्ञाय नमः ॐ नीतिविध्याधुरङ्गुणधराय नमः ॐ सर्वलक्षणसम्पन्नाय नमः ॐ सर्वावगुणवर्जिताय नमः ॐ समानाधिनिर्मुक्ताय नमः ॐ सकलाघमफारगाय नमः ॐ भृगवे नमः ॐ भोगकराय नमः ॐ भूमिसुरपालन नमः ॐ मनस्विने नमः नमः ॐ मान्याय नमः ॐ मायातीताय नमः ॐ महाशयाय नमः ॐ बलिप्रसन्नाय नमः ॐ अभयदाय नमः ॐ बलिने नमः ॐ बलपराक्रमाय नमः ॐ भवपाशपरित्यागाय नमः ॐ बलिबलिधविमोचकाय नमः ॐ घनाशयाय नमः ॐ घनाध्यक्षाय नमः ॐ कम्भुं ग्रीवाय नमः ॐ कलाधराय नमः ॐ कारुण्यरससंपूर्णाय नमः ॐ कल्याणगुणवर्णधनाय नमः ॐ श्वेताम्बराय नमः ॐ श्वेतवपुषे नमः ॐ चतुर्धुजसमस्मिताय नमः ॐ अक्षलमालाधराय नमः ॐ अचिन्त्याय नमः ॐ आक्षीणगुणभासुराय नमः ॐ नक्षत्रगणसंचाराय नमः ॐ नयदाय नमः ॐ नीतिमार्गधाय नमः वर्षप्रधाय नमः ॐ ऋषिकेशाय नमः ॐ क्लेशनाशकराय नमः ॐ चिन्तितार्थप्रधाय नमः ॐ शन्तमतये नमः ॐ देवी नमः ॐ चित्तसमाधिकृते नमः ॐ आदिव्यादिहराय नमः ॐ भूरिविक्रमाय नमः ॐ पुण्यदायकाय नमः ॐ पुराणपुरुषाय नमः ॐ पूज्याय नमः ॐ पुरुहूतादिसंस्मृताय नमः ॐ अजेयाय नमः ॐ विजितारतये नमः ॐ विविधा भरणोज्वलाय नमः ॐ कुन्दपुष्पप्रतीकाशाय नमः ॐ मन्दहासाय नमः ॐ महामतये नमः ॐ मुक्ता मुक्तापलसमानाभाय नमः ॐ मुक्तिदाय नमः ॐ मुनिसंस्तुताय नमः ॐ रत्नसिंहासनरूढाय नमः ॐ रथसधाय नमः ॐ अजितप्रभाय नमः ॐ सूर्यप्राग्देश सञ्चाराय नमः ॐ सुरसिरसिनुहृदे नमः ॐ तुलावृषभराशिष्याय नमः ॐ दुर्धराय नमः धर्मपालकाय नमः ओम भाग्यदाय नमः ओम कवये नमः ओम भव्यचरिताय नमः ओम भवपाश विमोचकाय नमः ओम गौड़देशेश्वराय नमः ॐ गोत्रे नमः ॐ गुणिने नमः ॐ गुणविभूषणाय नमः ॐ ज्येष्ठानक्षत्रसंभूताय नमः ॐ ज्येष्ठाय नमः ॐ श्रेष्ठाय नमः ॐ शुचिस्मिताय नमः ॐ अपवर्गप्रदाय नमः ॐ अनन्ताय नमः ॐ सन्थानपलदायकाय नमः ॐ सर्वैश्वर्यप्रदाय नमः ॐ सर्वगीर्वाणगुणसन्नुताय नमः इति श्रीशुक्र अष्टोत्तरशतनामावळी संपूर्णम् ॐ शुक्राय नमः